गौरीदशकं लीलालब्धस्तापितलुप्ता किलोकां लोकातितैर्योगिभिरन्तश्चिरमृग्यां बालादित्यश्रीणि समानद्युतिपुञ्जा त्याहारध्यानसमाधिस्थितिभाजा नित्यं चित्ते निवृतिकाष्ठां कलयन्ति सत्यज्ञानानन्दमयीं तां तनु चन्द्रापीडानन्दितमन्दस्मितवक्त्रा चन्द्रापीडालं कृतनीलालकभारा शप्त ब्रह्माणन्दमयीं तां तटिदाभाम् गौरि ष्मात् सूक्ष्मतनुस्तां सुकरूपा गौरीमम्बावम्बुरुहाक्षीमहमीडे नित्या शुद्धो निष्कलये को जगदि सः साक्षी कविधौ संहरणे च विश्वत्राणक्रीडनलोलां शिवपत्नी गौरीमम्बामं बुरुहाक्षीमहमीडे यस्याः कुक्षौलीनमकण्डं जगदण्डम् मेवा पत्या सार्धं तां रजतात्रौ विहरन्ति गौरीमम्बामं बुरुहाक्षी महमीडे यस्यामोतं प्रोतमशेष पि चरं चाप्यचरं च चा। तामध्यात्मज्ञानपद्यागमनीया गौरीमम्बामं बुरुहाक्षीमहमीडे अनाकारैः शक्तिकदम्बैर्भुवनानि कल्याणीं तां कल्पलतामानतिभाजा गौरीमम्बामं बुरुहाक्षीमहमीडे आशापाशक्लेशविनासं विदधा सामी सार्दाङ्गहरं तामभिरामां गौरीमम्बामं बुरुहाक्षी महमीडे प्रातःकाले भावविशुद्धः प्रनिधानात् भक्त्यानि ं जल्पति गौरी दशकं यः चां सिद्धिं सम्पदमग्र्यां शिवभक्तिं तस्यावास्यं पर्वतपुत्री विदधाति इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमाच्छङ्करभगवतः कृतौ गौरीदशकं सम्पूर्ण